तथा भूतमेव प्रस्तोतुं सिद्धाः। भावमिच्छति सर्वस्य नाभावे कुरुते मनः सत्यवादी मृदुर्दान्तो यः स उत्तमपुरुषः। यः स उत्तमपुरुषः। जो सबका कल्याण चाहता है, किसी के अमंगल की बात मन में नहीं लाता, और जो स्वयं कोमल मन का वो जितेंद्रिय है, वो ही उत्तम पुरुष कहलाता है। He is a superior being who wishes everyone well, who never nurses an ill will for anyone, who is truthful and soft-spoken, and who has conquered his senses. सत्यम उत्तमाः जनास्तु ते एव ये सर्वेषां हितं चिन्तयन्ति अहितभावं तु सर्वथैव संत्यजन्ति। प्रिय दर्शकाः, अस्माभिरपि प्रवाही वार्ताक्रमे दैशिको वैदेशिकश्च वार्ताक्रमः न कदापि त्यज्यते। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्य श्रव्य तंत्रीय समुपवेशन माध्यमेन फिक्की इति भारतीय वाणिज्योद्योग महासंघस्य 93तम्याः वार्षिक्याः साधारणसभायाः वार्षिक सम्मेलनं सम्बोधितम्। अवसरेऽस्मिन् तेन प्रोक्तं यत् प्रशासनं कृषिक्षेत्रीयः समेत्य सर्वेषां क्षेत्राणां बाधाः अपाकर्तुं सततं प्रयासरतं वर्तते। प्रधानमंत्री नरेंद्र मोदी नूतन संसद भवनस्य शिलान्यासं विहितवान्। 564 वर्गमीटर परिमित क्षेत्रे भवनमिदं निर्मीयते। तस्मै देवाधिब्रवन् अयं च ब्रह्मणस्पतिः। अत्रावसरे मोदिना प्रोक्तं यत् नूतनं भवनं स्वतन्त्रतायाः 75-वर्षपूर्त्यवसरस्य साक्षीरूपं समुद्भाव्य एकविंशः शताब्द्याः आकाङ्क्षाः पूरयिष्यति। पश्चिम बंगाल यात्रारतो भाजपा दलाध्यक्षस्य जेपी नड्डा वर्यस्य वाहनम् अभवत् आक्रान्तम्। ततः परं जेपी नड्डा वर्येण प्रोक्तं यत् पश्चिम बंगाल प्रशासनम् अराजकताया असहिष्णुतायाश्चैव नामान्तरम्। राज्यपालः जगदीप धनखड़ घटनामिमाम् आक्षिप्य लोकतंत्र कलंकरूपिणीं प्रत्यपादयत्। अशेषे देशे वाईफाई नेटवर्क रूपां सार्वजनीन वितन्तु संचार समन्विताम् अन्तर्जाल सेवां सज्जीकर्तुं मन्त्रिमण्डलेन स्वीकृतिः प्रदत्तास्ति। प्रधानमंत्री वाणी योजना सार्वजनिक दूरसञ्चार सेवा प्रदातृभिः सञ्चालयिष्यते। कोच्चि नगरं, लक्षद्वीपं, चान्तरा सबमरीन ऑप्टिकल फाइबर केबल कनेक्टिविटी इत्याख्या योजनापि अनुमतिं गता। कोविड-19 इति विषाणुरोग विरुद्धं सूच्यौषध निर्माणमधिकृत्य वर्ल्ड बैंक इत्येतद्वारा आयोजितं दक्षिण एशिया क्षेत्रीयम् अन्तर्मन्त्रालयोपवेशनं दृश्य श्रव्य तन्त्रीय सौविध्यम् उपयुज्य केन्द्रीय स्वास्थ्य मन्त्रिणा डॉक्टर हर्षवर्धनेन सम्बोधितम्। अत्रावसरे तेन प्रोक्तं यत् सम्पूर्णे संसारे 6,200 सूच्यौषधानां निर्माणं विविधेषु चरणेषु वर्तते। एतेषु 8 औषधानां निर्माणं भारते अस्ति जायमानम्। भारत स्थितैः 6 देशानां दूतावास प्रमुखैः, वैश्विक संस्था प्रमुखैः च हैदराबादे भारत बायोटेक अथ च ई-बायोलॉजिकल इत्यनयोः संस्थयोः यात्रा विहिता। भारतं कोविड-19 इति सूच्यौषधस्य बृहन् निर्मातृत्वं भजमानम् अमुं रोगं विरुध्य वैश्विकेषु प्रयासेषु स्वीयं महत्वपूर्णं योगदानं विधत्ते। ब्रिटेन देशे कोविड-19 इति संक्रामक रोगं विरुध्य सूच्यौषध प्रयोग कार्यक्रमः आरब्धः। सहस्रजनेभ्यः अस्य सूच्यौषधस्य प्रथमचाक्रिकम् औषधं प्रदत्तम्, अपि च लक्षजनेभ्यः मासान्ते तथा कर्तुं सम्भाव्यते। फाइज बायो एन्टेक इति संस्थाभ्यां कोविड-19 विरुद्धं सूच्यौषधमिदं सर्वथा सुरक्षितमस्ति प्रतिपादितम्। ज्योतिः यथा प्राचीनः अयं प्रवाही वार्ताक्रमः सर्वदैव अभिनव वार्ताः प्रवाहयति, तथैव प्राचीन शिक्षा पद्धति द्वारा अभिनवत्वं शक्यते सम्पादयितुम्। सत्यमुक्तं संजय। गुजरातस्य सलमा इत्याख्या मेधाविनी छात्रा तु पुराण निरूपित शिक्षा पद्धति समाश्रितमेव शोधकार्यं विहितवती। आयान्तु पश्यामस्तावत् वृत्त विशेषमिमम्। भारत राष्ट्रस्य संस्कृतेः वैविध्यम् 18 पुराणेषु 18उपपुराणेषु च वर्तते वर्णितम्। एतेषु पुराणेषु ज्ञान प्रज्ञान विज्ञानानुसन्धान विषयाः अतितरां सन्ति वर्णिताः। सर्वांगीण विकास संवर्धनाय उत्तमोत्तम शिक्षा पद्धति विषये
शिक्षा प्रबन्धन विषये प्रशिक्षण विषये च एतानि पुराणानि आधुनिकयुगे कथं सिद्धानि सन्ति सहायकानि इति सन्दर्भे बृहत् शोधकार्यं कृतवती गुजरात राज्यस्य अमरेली जनपद वास्तव्या सलमा कुरेशी। सलमा कुरेशी गुजरात राज्यस्य इंगोराला डांड नामके ग्रामे निवसति। प्रतिदिनं पवित्र पुराणं पठन्ती सा पुराणानि अपि अधीते निदिध्यासति च। अनया गुजरात विश्वविद्यालयतः पुराणेषु निरूपिता शिक्षा पद्धतिः एकम् अध्ययनम् इति विषये स्वकीयः शोधः संस्कृत भाषायां वर्षत्रये पूर्णः कृतो वर्तते। अस्माकं कृते विश्वविद्यालयस्य कृते एका ऐतिहासिका घटना अस्ति। वयम् इदानीं गौरवम् अनुभवामः। संस्कृता एका भाषा वर्तते, तां कदापि धर्मणा सह न तोलनीयम्। मयि संस्कृते रुचिरासीत्, अग्रे अपि संस्कृतस्य अध्यापिका भवितुम् इच्छा वर्तते। संस्कृत विषये स्नातकोत्तरे लब्ध स्वर्ण पदका सलमा कुरेशी स्वीय विद्यावारिधीय शोध प्रबन्धे पौराणिक शिक्षा पद्धतिः आधुनिक शिक्षा पद्धतौ कथं महत्वपूर्णा वर्तते इत्यपि प्रदर्शितवती। मजूरी કરીને મારી દીકરીને એટલે આગળ લાગી છું અને મારી દીકરી પીએચડી કરી એટલે હું બહુ ખુશ બની છું। તો તમારા પરિવારમાં કેવો સપોર્ટ થાય એનો? મારા પરિવારનો પૂરો સપોર્ટ છે, મારા પરિવાર બધું બહુ રાજી થયું છે। નહીં, હવે ઈ છોકરી આગળ વધશે કમાશે તો તમને શું ફાયદો થશે? મારે એનો ટેકો થશે, અમે આગળ આવશું। કેટલો પરિવાર તમે સાથે રહેશો? અમે 15 જણા રહી છીએ। सलमा कुरेशीतः प्रेरणां प्राप्तवती तदीय पितृव्यस्य पुत्री फरीदा कुरेशी अपि पुराण विषये गुजरात विश्वविद्यालयतः विद्यावारिधीय शोधकार्यं करोति। पौराणिकानुसन्धान क्षेत्रे कीर्तिमत्तां विरचितवती सलमा कुरेशी अद्य समाजे सौमनस्य सौहार्दस्य समरसतायाः वर्तते प्रतीकमूर्तिः, उत्साहमूर्तिः, प्रेरणामूर्तिश्च। भारतस्य सनातन परम्परायां सर्वेषां वर्गाणां समानरूपेण आस्थायाः सलमा कुरेशी वर्तते एकम् अन्यतमम् उदाहरणम्। वार्तावल्यै सुनीलः जोशी, डीडी न्यूज़। अहो, तस्याः कुटुम्बं संस्कृतेन भाषते इत्यपि अत्र विशेषः। प्रिय वीक्षकाः, न खलु वार्तावली विशेषता अवसिता अधुना। अस्माकम् अद्यतनः त्रिज्यातिथिरपि विशिष्टतां वर्धयति अद्य। अद्य त्रिज्या प्रभागे विराजते भारतीय प्रौद्योगिकी संस्थाने प्राध्यापक पदम् अलङ्कुर्वाणः श्रीमान् प्रतोषः। प्रौद्योगिकीय कार्येषु संलग्नोऽयं विविध शास्त्राध्यायी अपि वर्तते इति नूनं चित्ताह्लादकरं तथ्यम्। प्रस्तुमः ज्ञानवर्धकं तदेव साक्षात्काराङ्कनम्। साम्प्रतं वार्तावल्याः साक्षात्कार सरण्यां समुपस्थितोऽस्ति भारतीय प्रौद्योगिकी संस्थानगतः संगणक प्रवृत्तिः पटुः सहैव भारतीय शास्त्र तत्व निपुणः धीमान् डॉक्टर प्रतोषः। महोदय, अत्र भवतां स्वागतम् अस्ति। महोदय, भवान् भारतीय प्रौद्योगिकी संस्थान दिल्ल्यां कंप्यूटर टेक्नोलॉजी इत्यस्मिन् विभागे सहायकाचार्यः अस्ति। भवतः कार्यक्षेत्र विषये शोधक्षेत्र विषये च अस्मत् दर्शकान् बोधयतु। सत्यम्, अत्र अहम् आर्टिफिशियल् इंटेलिजेंस अथवा कृत्रिम बुद्धिमत्वम् अधिकृत्य छात्रान् अध्यापयामि। तस्मिन्नेव च विषये संशोधनकार्यं च करोमि। कृत्रिम बुद्धिमत्तायाः इदमस्ति लक्षणं। ज्ञानवद्भिः मानवैः यानि यानि कार्याणि क्रियन्ते तत्तत् कार्यकरणे संगणकयन्त्राणां प्रबोधनं। तत्र दृष्टान्तमेकं प्रदर्शयामि। वयं कस्यचन पुरुषस्य चित्रं दृष्ट्वा कस्येदम् इति जानीमः खलु। देवदत्तस्य इदं चित्रं, विराटस्य इदं चित्रम् इत्यादि। तथैव यदि एकं संगणकं चित्रं दृष्ट्वा कस्य तत् चित्रम् इति निर्धारणं कुर्यात् तदा
तस्य कृत्रिमबुद्धिमत्ता अस्ति इति प्रवक्तुं शक्नुमः। इयं च विमानपत्तनादिषु स्वरूपावबोधने उपयुज्यते। एवमादीनि भवन्ति बहूनि उदाहरणानि। अस्माकं तु शोधालये वयं विशेषतः वैद्यकीयक्षेत्रे कृत्रिमबुद्धिमत्तां संयोजयितुं प्रयतामहे। अस्माकं राष्ट्रे तु जनाः सन्ति बहवः, किन्तु तेषां कृते यावन्तः वैद्याः अपेक्षन्ते तावन्तः न सन्ति खलु। तस्मात् वयं विचारयामः यत् सङ्गणकम् उपयुज्य वैद्यानां साहाय्यं स्यादिति। तत्रापि उदाहरणमेकं भवतीदं। वैद्याः सूक्ष्मदर्शिनीतः जीवकोशान् प्रमाप्य रोगस्य कारणानि बोधयन्ति। वयं तावत् कृत्रिमबुद्धिमत्ता द्वारा सङ्गणकाय जीवकोशानां चित्राणि प्रदर्श्य रोगाणां कारणम् ऊहामहे। अत्र पश्यन्तु, इदमेकं कोशस्य चित्रं भवति। अत्र कृत्रिमबुद्धिमत्ता स्वयमेव सूचयति अस्मिन् विभागे वर्तते कारणं रोगस्य इत्यादि। सम्यक् उक्तं भवता। भारतीय प्रौद्योगिकी संस्थानेषु प्रवेशार्थं नैकाः प्रयासाः छात्रैः क्रियन्ते। ईदृशेषु संस्थानेषु किं वैशिष्ट्यं वर्तते यत् अन्यत्र न लभ्यते? तथ्यमिदं यत् छात्राः प्रस्पर्धन्ते विद्यां प्राप्तुम् अत्र इति। मम चित्तानुसारेण अयं तत्र हेतुः। अत्र प्राप्तविद्याः प्रतिष्ठितासु बहुराष्ट्रीयसंस्थासु उद्योगं लभन्ते। तत्रापि कारणद्वयं प्रधानतया प्रकल्पयामि। आद्यं तावत् अत्रत्याः अध्यापकाः स्वस्वक्षेत्रेषु अतिचिरं शोधकार्यं कुर्वन्तः विश्वप्रख्याताः विद्वांसः भवन्ति। तथा च अत्र न केवलः ग्रन्थस्थः विषयः पाठ्यते, अपि तु वयं समस्यापरिहार उपायान्, प्राब्लम् साल्विङ्ग् स्किल्स् इति यद्वदन्ति तान् ज्ञापयामहे। तेन च लब्धव्युत्पत्तयः छात्राः स्वस्वकार्यक्षेत्रेषु अनुभूयमानं यत्किमपि काठिन्यं निवारयितुं सन्नद्धाः भवेयुः। द्वितीयं च कारणं भवति छात्राणां स्वप्रतिभा। अत्र ये आगमिष्यन्ति ते प्रायः स्वयं प्रतिभाशालिनः एव भवन्ति। तदुपरि च तादृशानां बहूनां मेलनं च अत्र सम्भवति। तथा च परस्पर उद्भावनेन स्पर्धाबुद्ध्या च सर्वे श्रेयः प्राप्नुवन्ति। अन्यः एकः विषयः अस्ति। अपि च अत्र लब्धविद्याः न केवलम् अन्यत्र उद्योगं काङ्क्षन्ते, किन्तु स्वयं नूतन उद्यमं प्रकल्प्य उद्योगान् सृजन्ति च। तथा च राष्ट्रस्य आत्मनिर्भर्य साधनार्थं च स्वयोगदानं दास्यन्ति। साधु, भवान् विज्ञानेन साकं भारतीयशास्त्राण्यपि अधीते इति जानामि। उभयत्र रुचिः कथं सम्पादिता भवता? आर्टिफिशियल् इंटेलिजेंस इत्यस्मिन् क्षेत्रे भारतीयशास्त्राणाम् उपयोगः अस्ति वा? आम्, आबाल्यमहं संस्कृतभाषायाः भारतीयतत्त्वशास्त्राणां च विद्यार्थी अस्मि। मात्रा प्रचोदितः अहं 20 वर्षेभ्यः प्रतिदिनं सायं प्रातश्च 3-4 पर्यन्तं भारतीय न्याय द्वैताद्वैत वेदान्तशास्त्राणि आङ्ग्लविद्यालयेन साकमेव नैकेभ्यः गुरुभ्यः अधीतवान्। अस्माकं शास्त्राणां रचनाशैली एव भवति वैज्ञानिकी। न्यायशास्त्रं वा भवतु, व्याकरणवेदान्तशास्त्रे वा स्यातां, सर्वत्र प्रमेय उपस्थापनक्रमः, प्रमाणपद्धतिः इत्येतत् सर्वम् अध्येतुः बौद्धिकचिन्तना सामर्थ्यम् अभिवर्धयति। ततश्च अधीतभारतीय तत्त्वशास्त्रः यः कोऽपि पुमान् आधुनिकेष्वपि विषयेषु नैपुण्यं साधयति इति निश्चयो मम। तत् एव स्यात् अन्यद्वा स्यात्। अपि च सर्वोऽपि शास्त्रीयो विषयः स्वप्रामाण्यार्थं पाश्चात्येन विज्ञानेन साकं साक्षात् समन्वयेत इति नियमो नास्ति। यतोहि प्राचीनतत्त्वशास्त्रस्य आधुनिकविज्ञानमतस्य च अस्ति विषयभेदः। विज्ञानं तावत् लौकिकान् विषयान् अधीते, परन्तु तत्त्वशास्त्रेषु पारमार्थिकाः अर्थाः विचार्यन्ते। उक्तेप्येवं प्राचीनग्रन्थेषु कानिचन बीजकल्पनानि लभ्यन्ते, यानि AI करणे उपयुक्तान्यपि भविष्यन्ति। यथा न्यायशास्त्रस्थ अन्विताभिधानकल्पनायाः NLP अथवा नेचुरल लैंग्वेज प्रोसेसिंग मध्ये अटेन्शन इति कल्पनायाश्च अस्ति परस्परं महत् साम्यं। सूक्ष्मदर्शिभिः तत्र तत्र विद्यमानान् शास्त्रस्थान् प्रमेयान् AI अनुसन्धाने शक्यते प्रस्थापयितुम्। अहमपि AI तथा व्याकरणशास्त्रयोः मध्ये विद्यमानसादृश्यविषये शोधकार्यं च कुर्वन् अस्मि। सम्यक् उक्तं भवता। पुनश्च एका अन्या पृच्छा अस्ति। अस्मिन् विज्ञानाधारिते काले भारतीयतत्त्वशास्त्राणाम् अध्ययनस्य का आवश्यकता? साध्वपृच्छत् भवान्।
यस्य कस्यापि शास्त्रस्य अध्ययनं न केवलं द्रव्यसम्पादनाय क्रियते अपि तु भवन्ति बहूनि अन्यानि प्रयोजनानि अर्थसम्पादनात् वर्तते। यथा सङ्गीतशास्त्रस्य मनोरञ्जकत्वं प्रयोजनं, किञ्च सन्ति तादृश्याः अपि जिज्ञासाः याः सन्तुलितजीवितार्थं, शान्त्यर्थं, नैतिकव्यवहारार्थं च प्रमुखाः, किन्तु पाश्चात्यशिक्षणपद्धतौ अस्पृष्टाः एव। यथा सत्यं किं, न्यायं किं भवति, अहं कः, किं वा जीवितस्य कृत्यं भवति, कामक्रोधमात्सर्यादिभिः साकं कथं वा वर्तितव्यं, मनश्शान्तिः कुतः लभ्यते, एतादृशः सहस्रशः वर्तन्ते पृच्छाः, याः भारतीयवेदान्ततत्त्वग्रन्थेषु चर्विताश्च। अस्मिन् अतितमां संस्पर्धमाने जगति खिन्नोद्विग्नमनस्सु सत्सु आत्महननादिकं कुर्वत्सु युवसु मनश्शान्त्यर्थं भारतीयतत्त्वशास्त्राणाम् अध्ययनम् अत्यावश्यकम् इति मन्ये। सम्यक् रूपेण शास्त्राणां महत्त्वं वर्णितं भवता। भवान् द्वैतवेदान्ते कृत भूरि परिश्रमः इति शृणोमि। एतद् विषये किमपि नूतनं तत्त्वम् अवबोधयतु। 12 शताब्दीकेन कर्णाटकदेशवासिना श्रीमन्मध्वाचार्येण प्रस्थापितोऽयं तत्त्ववादः अथवा द्वैतवादः। तत्सिद्धान्ते अपूर्वाः विषयाः बहवः प्रमाणपुरस्सरेण निरूपिताः। नैके प्रश्नाः आस्तिक्यवादे इदानीन्तनैः अपि चोद्यन्ते, तेषां सर्वेषां चर्चा अस्ति मध्वसिद्धान्ते। उदाहरणत्वेन अहं विषयमेकं संक्षेपतः निरूपयामि। आधुनिकानां दि प्रॉब्लम ऑफ इविल इति भवति चोद्यमेकं। तदेवं वर्तते, यदि ईश्वरः सर्वं सृजति तर्हि कुतो वा जनानां मध्ये महदिदं वैषम्यं वर्तते च वैषम्यं, तस्मात् ईश्वरः नास्ति इति। मध्वसिद्धान्ते अस्य एवं समाधानं भवति। तत्सिद्धान्ते जीवानां स्वरूपतः भेदः, योग्यतायाः इयत्ता, जीवसंख्यायाः अनन्त्यं, जीवानां कालेन नित्यत्वं च अङ्गीक्रियते। तथा च ईश्वरः जीवान् न सृजति, किन्तु अनादितः विद्यमानानेव तान् केवलं स्वस्वयोग्यतानुसारेण स्वस्वकर्मसु प्रेरयति। एवञ्च सति परिदृश्यमानं वैषम्यं स्वाभाविकमेव सञ्जातं, न तु ईश्वरकृतम्। अत एव प्रॉब्लम ऑफ इविल मुद्भावयति इति। अपरः अन्यः मुख्यः विषयः वर्तते, मध्वाचार्यः एक एव सिद्धान्तस्थापकः, यः भारतीय वाङ्मयस्य वेद उपनिषत् पुराण महाभारत रामायणादिकस्य सर्वस्यापि स्व अपूर्व व्याख्या मुखेन एकवाक्यतां प्रदर्शयामास। सः आह, शास्त्रेषु सर्वत्र ऐकमत्यं वर्तते, न तु भिन्नमतीयकत्वम् इति। सन्ति अन्याः अपि बह्व्यः अपूर्वताः तत्सिद्धान्ते। अहं तु समयाभावात् मया तु समयाभावान् नोपादीयन्ते। सत्यं महोदय, धन्यवादः। विज्ञानेन साकं संस्कृतस्य, संस्कृतेन साकं विज्ञानस्य एवमेव संगतिः स्यात्। तत् संगति निमग्नाः अधिकाधिकाः जनाः स्युः इति शुभम् आकाङ्क्ष्य नमामि। ईश्वरानुग्रहात् तादृशाः जनाः भवेयुः इति प्रार्थयित्वा नतिततिः समर्प्यन्ते। नमांसि। ज्योतिः श्रद्धावान् भूत्वा एकाग्र मनसा च विहितं कार्यं सर्वदैव सर्वैः संस्मर्यते। सत्यम् अभिहितं संजय। यथा शनैः गच्छन्ति पिपीलिका योजनानां सहस्रम् अधिगच्छति, तथैव पदकन्दुकक्रीडायाः क्रीडकोऽपि एकः शनैः शनैः गोलकानां शतशृङ्खलामेव समधिगच्छत्। हैंड ऑफ गॉड अर्थात भगवतो हस्तः पदकंदुक क्रीडा जगतः तादृशो गोलांकः यः वर्तते कुख्यातः युगपदेव परं सुख्यातोऽपि। केन न श्रुतं स्यात् तद् विश्रुत गोलांक विषये। दर्शकाः वयं संस्मारयामः डिएगो माराडोना नाम ध्येयं प्रसिद्धम् ऐन्द्रजालिकं पदकंदुक क्रीडायाः क्रीडकचरम्। दलयोः इयमेव आसीत् सा स्पर्धा या डिएगो माराडोनां प्रादात् सार्वकालिकीम् अक्षयां कीर्तिम्। स्यामेव स्पर्धायां विहितस्तेन गोलाङ्कः अपरः अविस्मरणीयः, यं वदन्ति जनाः गोल ऑफ द सेंचुरी अर्थात् शताब्दीकं गोलाङ्कम्।
डिएगो माराडोना असौ स्वनामधन्यः पदकन्दुकक्रीडायाः चपलः क्रीडकः। तेन न केवलं स्वक्रीडा कौशल्यमेव प्रस्तुतम्, अपितु विश्वस्मिन् विश्वे पदकन्दुकक्रीडायाः प्रसिद्धस्वरूपमपि प्रदर्शितम्। वस्तुतः क्रीडायाम् अस्यां यदि स्निह्यन्ति जनास्तर्हि एतत् कारणभूतं स्वयं माराडोना चापल्यमेव। तदीय कौटुम्बिकम् आरम्भिकं जीवनमासीत् विपन्नतामयम्, अत एव सम्पन्नता साधनाय समुद्यतः माराडोना अदर्शयत् स्वीयाम् असाधारणीं क्रीडा प्रतिभाम्। 1920-शततमाब्दीक्यां पदकन्दुक विश्वचषक प्रतियोगितायाम् असावतीर्णः प्रथमवारम्, यत्र केवलं गोलाङ्कद्वयमेव समर्जितुं समर्थोऽभवत् असौ। तदीयं दलम् उपान्त्यचक्रेऽपि प्राविशत्। तस्मिन् विश्वासप्रवेशोऽप्ययं भूतः यत् तदीये दले विश्वविजेतृपदमाप्तुम् अस्त्येव सामर्थ्यम् इति समार्जयत्। तेन 5 गोलाङ्काः विहिताः। 5 गोलाङ्कप्रतिष्ठितपदकेन गोल्डन् बॉल अवार्ड इत्येतेनापि। एवं न तदीये देशे एव अपितु निखिलजगत्येव डिएगो डिएगो इत्येतन्नाम अभिभवत् गुञ्जितं भृशम्। असौ तात्कालिकोऽभवत् सर्वप्रियः प्रसिद्धः जनोऽपि। ततस्तेन 97-अधिकैकोनविंशतिशततमाब्दीके स्वजन्मदिवसावसरे पदकन्दुकक्रीडातः गृहीतः सन्न्यासः। आधुनिकान् मेस्सी, रोनाल्डो, नेमर सदृशान् सम्प्रेर्य एव क्रीडायाम् अस्याम् असौ प्रशिक्षकपदमपि न्यभालयत्। विगते नवंबर मासिके अहनि हृद्गतिरोधकारणात् असौ विद्युदिव तीव्रतया स्वकौशल प्रदर्शकः नक्षत्रं भवितुमेव दिवं प्रयातः। कन्दुकं प्रति तदीयाद्भुतं चापल्यं संस्मर्य समर्प्यते वार्तावलीयोऽयं संस्कृतश्रद्धाञ्जलिः। रजा तौसिफ नारायण दत्त मिश्र विहितं वार्तावली वृत्तं डीडी न्यूज। अनारतं स्वीय क्रीडा कौशलेन लक्षाधिक जनानां मनस्सु स्वीय स्थान स्थापकोऽयं क्रीडकः सर्वदैव संस्मरिष्यते। प्रिय वीक्षकाः, भवद्भिरपि संस्मर्यते वा अभिनव स्पर्धागीतम्? यक चतुर नार करके सिंगार, यक चतुर नार करके सिंगार, मेरे मन के द्वार ये घुसत जात, हम मरत जात, अरे चतुर नार करके सिंगार। परसा गग गरि दिसा दरिस ददप परदरि गरि ददप पकर, चतुर नार करके सिंगार। अतिशीघ्रं प्रेषयन्तु गीतानुवादं भवन्तः, यतः स्पर्धा विजेतुः नामोद्घोषणं तु यथापूर्वम् आगामि शनिवासरे एव सुनिर्धारित पूर्वमेव। अनेन सह एव भवद्भिः स्वीय पत्राणि अपि सम्प्रेषणीयानि। प्रिय दर्शकाः, अर्धहोरात्मकः कालः अधुनास्ति अवसितः। आगामि सप्ताहे पुनरागमनाय अत्रैव विरम्यते अस्माभिः। नमो नमः। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। शेषतल्प सुख निद्रित राम, ब्रह्माद्यमर प्रार्थित राम। चंड किरण कुल मंडन राम, श्रीमद्दशरथ नंदन राम। कौसल्या सुखवर्धन राम, विश्वामित्र प्रियधन राम। घोर ताटका घातक राम, मारीचादिनि पातक राम। कौशिक मख संरक्षक राम, श्रीमद हल्योद्धारक राम। गौतम मुनि संपूजित राम।